अथ प्रतिजीवं बद्धमुक्तव्यवस्था सिद्ध्यर्थं याः अविद्याः कल्प्यन्ते ताभिरेव जीवभेदोऽपीति मनुषे। अस्य अर्थः अन्योन्याश्रयः उक्तः भवता, अन्योन्याश्रयः नास्ति। बद्धमुक्तव्यवस्था सिद्ध्यर्थं जीवेषु अविद्याः कल्पनीयाः। बद्धमुक्तव्यवस्था सिद्ध्यर्थं जीवेषु या अविद्या कल्प्यते स्वैव अविद्या जीवभेदकल्पिकापि। तत्र जीवकल्पनं जीवभेदकल्पनम् इति द्वैविध्यं नास्ति। या अविद्या जीवं कल्पयति तदेव जीवभेदसिद्धः। यतः अविद्यान्तरेण खलु जीवान्तरं सेत्स्यति। तर्हि दोषः नास्ति। तत्र उच्यते जीवभेदसिद्धौ अविद्याः सिद्ध्यन्ति, अविद्यासु सिद्धासु जीवभेदसिद्धिः इति अन्योन्याश्रयः। पश्यतु, नाना अविद्याः सिद्ध्यन्ति, नाना अविद्याः स्वीक्रियन्ते इति भवता उच्यते। नाना अविद्याः स्वीक्रियन्ते चेदपि इतरेतराश्रयत्वं वर्तते। कथम् इति चेत् ज्ञप्तो अन्योन्याश्रयः। जीवभेदसिद्ध्यर्थम् अविद्याभेदः कल्प्यते, ताः सिद्ध्यन्ति। भिन्नाः अविद्याः सिद्ध्यन्ति। भिन्नाः अविद्याः सिद्ध्यन्ति चेत् भिन्नाः जीवाः सिद्ध्यन्ति। ज्ञप्तौ उत्पत्तौ इति उभयम् एकमेव। कल्पनायां किल उच्यते। जीवभेदक्लुप्तौ अविद्याभेदसिद्धिः, अविद्याभेदसिद्धौ जीवाः भिन्नाः सिद्ध्यन्ति इति। बीजाङ्कुरन्यायः अत्र वक्तुं न शक्यते। कुतः इति चेत् बीजाङ्कुरस्थले अन्यद्बीजम् अन्यस्य इति रीत्या तत्र स्वीक्रियते। एकं बीजम् अङ्कुरस्य उत्पादकम्। तस्मात् बीजान्तरं जायते। अत्र तु याभिः अविद्याभिः जीवाः कल्प्यन्ते तानेव आश्रित्य अविद्याः सिद्ध्यन्ति इत्युक्तो कथम्? तत्र उच्यते बीजाङ्कुरन्यायः मया उच्यते। कथम्? पूर्वजीवाश्रयाभिः अविद्याभिः उत्तरोत्तरजीवाः कल्प्यन्ते। तर्हि बीजाङ्कुरन्यायः इव अत्रापि अनुपत्तिर्नास्ति। बीजाङ्कुरन्याये इव अत्रापि अनुपत्तिर्नास्ति चेत् तथा सति सः दोषः अन्योन्याश्रयरूपः बाधितः। परन्तु अन्ये दोषाः भवन्ति। जीवानां नाशप्रतियोगित्वं भङ्गुरत्वम् आयाति। अकृताभ्यागमः कृत विप्रनाशप्रसङ्गः। अकृताभ्यागमः नाम जीवाः यदि अनित्याः तर्हि कश्चित् जीवः ज्योतिष्टोमम् अनुष्ठितवान्, स तु नष्टः। ज्योतिष्टोमफलम् अन्यस्य जीवस्य आयास्यते। कृतस्य ज्योतिष्टोमस्य फलम् अस्य जीवस्य न भविष्यति इति। जीवानां भङ्गुरत्वमपि भवति इति। यतः जीवाः अविद्यासिद्धाश्चेत् जीवाः अनित्याः भवन्ति किल। इदानीं पूर्वजीवाश्रयाभिः
अविद्याभिः इति पक्षः खण्डितः। ब्रह्मणः अविद्याभिः जीवभावाः कल्प्यन्ते इति पक्षोऽपि अतएव निरस्तः। पूर्वपूर्व जीवभाव आश्रयाभिः इति वर्तते। पूर्वपूर्व जीवभाव आश्रयाभिः इत्यस्य कोऽर्थः चेत् पूर्वपूर्व जीवकल्पिकाभिः इत्यर्थः। अथवा एवमर्थः। अतः ब्रह्मणः पूर्वपूर्व जीवाश्रयाभिः अविद्याभिः उत्तरोत्तर जीवभावः कल्प्यते। ब्रह्मणः जीवभावः कल्प्यते इत्यपि अतएव निरस्तम् इत्युच्यते। अत्र अतएव ब्रह्मणः इत्युक्तं किल। तत्र एवम् अवतारिका स्थापिता उत्तमस्वामिभिः जीवभाव संततौ सत्यामपि न जीवव्यक्ति संततिः इति मतमपि निरस्यति अतएवेति। जीवभाव संततिः यद्यपि भवति तथापि जीवव्यक्ति संततिः नास्ति। जीवः एकः एव। जीवव्यक्तिस्तु एकैव जीवभावास्तु संतताः भवन्तु इति कैचिदुक्तम्। तत्र उच्यते जीवभावस्य भङ्गुरत्वादेव इति अतएव इति समाधानम् उक्तमस्ति। पंक्त्यर्थः एवं वर्तते। अतएव ब्रह्मणः पूर्व जीवभावाश्रयाभिः अविद्याभिः उत्तरोत्तर जीवभाव कल्पनम् इत्यपि निरस्तम् इति। ब्रह्मैव जीवः। जीवस्तावत् ब्रह्मापेक्षया नान्यः। जीवानाम् अनित्यत्वापत्तिः इति भवता उक्तं किल। सः दोषः नास्ति। जीवभावाः अनित्याः भवन्तु इत्युक्तौ तदानीमपि अयं दोषः भवति। तर्हि जीवभावस्य अनित्यत्वम् आगतम्। जीवभावस्य अनित्यत्वे आगते सति पूर्वोक्त एव दोषः। पूर्वपूर्व जीवभाव आश्रयाभिः अविद्याभिः उत्तरोत्तर जीवभाव कल्पनम् इत्यपि निरस्तम्। ब्रह्मणः पूर्वपूर्व जीवभावाश्रयाभिः नाम जीवभाव कल्पिकाभिः अविद्याभिः इत्यर्थः। पूर्वपूर्व जीवभाव कल्पिकाभिः अविद्याभिः उत्तरोत्तर जीवभावः भवति। तथा नास्ति। पूर्वपूर्व जीवभाव आश्रयाभिः इत्यस्य पूर्वपूर्व जीवभाव समानाधिकरणाभिः इत्यर्थः। पूर्वपूर्व जीवभावः यत्र वर्तते ब्रह्मणि तत्र वर्तमानाभिः अविद्याभिः उत्तरोत्तर जीवभावः कल्प्यते। जीवस्तु न अनित्यः इति कश्चित् वदति चेदपि अयमेव दोषः भवति। भङ्गुरत्वापत्तिः जीवभावस्य भविष्यति एव। अत एव जीवभावस्य भङ्गुरत्वादेव इति। तत्तु निषिध्यते न जायते म्रियते वा। एक
अहम श्रुतप्रकाशिकां पठामि। एवं जीवाख्यधर्मिणः प्रवाह अनादित्वकल्पने दूषणमुक्तम्। जीवत्व धर्म तत्कल्पक अविद्ययोः प्रवाह अनादित्वेपि उक्तं दूषणम् अधिदिशति अतएवेति। पूर्वं जीवाः अनेक इत्युक्तम्, इदानीं जीवत्वम् अनेकम् इत्युच्यते। पूर्वपूर्वजीवाश्रयाभिः इत्यत्र तत्तत् आश्रय अविद्यया तदुत्तर जीवभावकल्पनमित्यर्थः इति। भवता किं पृष्टम्? नैवेद्यं निदेव विभक्तिरेत्र व्यक्तेषु एव नित्यत्वम् उक्तं किल। इदानीं व्यक्तेः नित्यत्वम् अस्ति एव, एकैव जीवः अस्ति, स तु नित्यः एव। जीवभावस्य एव नित्यत्वं कस्यचित् किल। तेन तत्र किं भवति, न जायते म्रियते वा पश्यति इति जीवभावविशिष्ट वस्तुनः किल उत्पत्ति निरोधाभावः उक्तः। जीवभावः अनित्यश्चेत् तद्विशिष्टं वस्तु कथं नित्यं भवेत्? तत्र न जायते म्रियते वा पश्चित् जीवस्य विषये उक्तः। जीवभावविशिष्ट वस्तु विशेषणस्य जीवभावस्य अनित्यत्वे कथं नित्यं भवेत्? अविद्या प्रवाहे अभ्युपगम्यमाने तत्तत्कल्पित जीवभावस्यापि तद्वत् प्रवाहानादिता स्यात् न ध्रुवभावता न ध्रुवरूपता तदेव उच्यते। अविद्या प्रवाहः यदि स्वीक्रियते तत्तत्कल्पित जीवभावोऽपि प्रवाहानादि स्यात् तर्हि जीवभावः ध्रुवः न भवति। परन्तु आमोक्षात् जीवस्य ध्रुवत्वमिष्टं न सिद्ध्येत्। मोक्षपर्यन्तं जीवः एक एव इति किल स्वीक्रियते अद्वैतिभिरपि। अस्माकं सिद्धान्ते जीवस्य सर्वदा सत्त्वं, परन्तु जीवस्य सर्वदा सत्त्वं नास्ति चेदपि आमोक्षाच्च जीवस्य ध्रुवत्वमिष्टं न सिद्ध्येत्। यच्चोक्तम् अविद्याया अवस्तुरूपत्वेन अनुपन्नतैकवेषायाः न इतरेतराश्रयत्वादयः वस्तुदोषाः अनवकृत्यम् आवहन्ति इति। अविद्यायाः अवस्तुरूपत्वेन तत्र अनुपन्नतैकवेषत्वात् इतरेतराश्रयत्वादयः दोषाः तत्र दोषाः न भवन्ति, अनवकृत्यं न आवहन्ति, अनुपत्तिसम्पादकाः न भवन्ति इत्युक्तम्। तत्र उच्यते यदि अविद्या नियमानुवर्तिनी नास्ति तर्हि मुक्तान् परं ब्रह्म च आश्रयेत् अविद्या। मुक्तस्यापि अविद्या भवतु, परं ब्रह्मापि अविद्यावद् भवतु। न ब्रह्मशुद्ध विद्यारूपा वर्तते, ब्रह्म शुद्ध विद्यास्वरूपं वर्तते। अशुद्धिरूपा अविद्या कथं तत्र भवेत् इति चेत् तर्हि उपपत्तिम् अनुवर्तते वा विद्या इति। एवं तर्हि उक्ताभिः उपपत्तिभिः जीवानपि नाश्रयेत्। कृतः न अकृताभ्यागो प्रसङ्गः अविद्याकल्पितत्वे जीवस्य अन्योन्याश्रयादिः भवति, कृतहान्यादिः भवति इत्यादिः उपपत्तिः यदि चिन्त्यते तर्हि इयम् अविद्या जीवानपि नाश्रयेत्। किञ्च जीवाश्रयायाः अविद्यायाः तत्त्वज्ञानात् नाशः इति स्वीक्रियते तदानीं जीवः नश्येद्वा न वा? अविद्या नष्टा, जीवः न नश्येत् चेत् तर्हि अविद्यानाशेऽपि अनिर्मोक्षः। जीवभावस्तु वर्तते किल। यदि नश्यति तर्हि स्वरूपोच्छित्तिलक्षणः मोक्षस्य। स्वरूपस्यैव नाशः इति मोक्षः कस्य मते भवति? योगाचारमते भवति। अद्वैतसिद्धौ
दुर्घटत्वम् अविद्यायाः भूषणं न दूषणम् इत्यंशः तत्र विचारितः। तत्र पूर्वपक्षिणा उक्तम् मणिकृपाणदर्पणादिषु उपलभ्यमानं मुखमलिनत्वविमलत्वादिकम् यथा वा वस्तुतः मुखगतं न भवति तद्वत् शुद्ध्यादिकं सर्वमपि व्यवस्थाप्यते। प्रतिबिम्बभूताः जीवाः अविद्यायां ब्रह्म भवति बिम्बः प्रतिबिम्बाः जीवाः अविद्यायां ये दोषाः भवन्ति ते तत्र जीवे भवन्ति, प्रतिबिम्बे भासन्ते। ब्रह्मणः निर्दोषत्वं वर्तते एव इति उपवादितम्। तत्र प्रश्नः क्रियते अल्पत्वमलिनत्वादयः दोषाः औपाधिकाः अविद्याप्रयुक्ताः इत्युच्यते किल, कदा नश्येयुः? कृपाणादि उपाध्यपगमे इति चेत् तदानीम् अल्पत्वाश्रयः प्रतिबिम्बं तिष्ठति वा न वा? यदि तिष्ठति कृपाणादि अपगमेपि प्रतिबिम्बं यदि तिष्ठति तर्हि जीवस्यापि उपाधिभूतायाः अविद्यायाः अपगमेपि स्थितिः स्वीकर्तव्या स्यात्। यदि नश्यति इत्युच्यते तद्वदेव जीवनाशात् स्वरूपोच्चित्तिलक्षणः मोक्षस्य। यदि जीवः नश्यति इत्युच्यते, यदि प्रतिबिम्बं नश्यति, कृपाणादि उपाध्यपगमे प्रतिबिम्बं न तिष्ठति नश्यति इत्युच्यते चेत् तर्हि तत्स्थानीयः जीवोऽपि नश्यति, तर्हि स्वरूपोच्चित्तिलक्षणः मोक्षस्य। प्रथमविकल्पः किमर्थं क्रियते? न तिष्ठति एव किल, प्रति उपाध्यपगमे अवश्यं न तिष्ठति। सत्यं। किमर्थं तथा विकल्प्यते इति चेत् स्पष्टीकरणार्थं। तिष्ठति वा न वा? तत् तिष्ठति चेत् जीवोऽपि तिष्ठति, तत् स्थानीयः, तर्हि अनेन मोक्षप्रसङ्गः। न तिष्ठति चेत्, नश्यति चेत् जीवस्य स्वरूपोच्चित्तिलक्षणः मोक्षः भवति। तत्का भवति? यत्र विकल्पः क्रियते सर्वासु कोटिषु अभिमतत्वं न शङ्कनीयम्। तथा वैशद्यार्थं विकल्प्य खण्डनं क्रियते। किञ्च यस्य हि अपुरुषार्थरूप दोषप्रतिभासा तस्य तदुच्छेदः पुरुषार्थः। किञ्च यस्य हि अपुरुषार्थरूप दोषप्रतिभासः तस्य तदुच्छेदः पुरुषार्थः। यस्य पुरुषस्य औपाधिकदोषप्रतिभासः तस्य तदुच्छेदः पुरुषार्थः। एवं किल कश्चित् पुरुषः तस्य अपुरुषार्थरूपः दोषप्रतिभासः वर्तते। वस्तुतः दोषो नास्ति, दोषप्रतिभासः तस्य पुरुषार्थः, तस्य तदुच्छेदः पुरुषार्थः। दोषप्रतिभासनिवृत्तिः पुरुषार्थः। तत्र औपाधिकदोषप्रतिभासः वर्तते किल, उपाधिप्रयुक्तः दोषप्रतिभासः बिम्बस्थानीयस्य ब्रह्मणः स्वीक्रियते, प्रतिबिम्बस्थानीयस्य जीवस्य स्वीक्रियते, उत अन्यस्य कस्यचित् स्वीक्रियते इति विकल्पः। बिम्बस्थानीयस्य ब्रह्मणः स्वीक्रियते, प्रतिबिम्बस्थानीयस्य जीवस्य स्वीक्रियते, अन्यस्य कस्यचित् स्वीक्रियते वा इति प्रश्नः।
तत्र आद्ययोः कल्पयोः दृष्टान्तोऽयं न सङ्गच्छते। कथम् इति चेत् ब्रह्म बिम्बस्थानीयम्, तस्य दोषप्रतिभासः इति चेत् तद् न युक्तम्। कुतः इति पश्यतु, दृष्टान्ते मुखस्य मुखं तावत् दृष्टान्तः, ब्रह्म तावत् दाष्टान्तिकम्। मुखस्य तावत् दृष्टान्तस्य अल्पत्वादिदोषप्रतिभासः अल्पत्वादिदोषप्रतिभासः अस्ति वा? मुखस्य वा तत्प्रतिबिम्बस्य वा अल्पत्वादिदोषप्रतिभासः वर्तते वा? तत्र भवता प्रष्टुं शक्यते, का अनुभूतिः? मुखस्थाने ब्रह्मणः अल्पत्वादिदोषप्रतिभासः इत्युच्यते। का अनुभूतिः? अल्पत्वादिदोषः उपाधिकृतः, सः दोषः तत्र वर्तते, मुखे वर्तते इति अस्य प्रतिभासः वर्तते। का अनुभूतिः इति चेत् अस्य प्रतिभासा भवेत्, मुखस्य प्रतिभासा अस्ति वा? मुखं तु अचेतनं, तदेव वदति मुखस्य मुखप्रतिबिम्बस्य च अल्पत्वादिदोषप्रतिभासशून्यत्वात् इति। मुखप्रतिबिम्बस्य इति कुतः उक्तम् इति चेत् बिम्बस्थानीयस्य ब्रह्मणः प्रतिबिम्बस्थानीयस्य जीवस्य इति पक्षद्वयस्यापि एकेन वाक्येन निरासः। न हि मुखं तत्प्रतिबिम्बं वा चेतयते। ब्रह्मणः दोषप्रतिभासे ब्रह्म अविद्याप्रसङ्गश्च, ब्रह्मणः दोषप्रतिभासा इति भवति, तर्हि ब्रह्मणि अविद्या स्वीकृता स्यात्। तृतीयकल्पः अन्यस्य कस्यचित् अयं दोषप्रतिभासा भवति, जीवाज्ञानखण्डनं प्रचलति चेत् जीवब्रह्मव्यतिरिक्तः द्रष्टा कोऽपि अन्यः नास्ति। अनन्तरम् अन्यः प्रश्नः, अविद्याकल्प्यस्य जीवस्य कल्पकः कै इति निरूपणीयम्। अविद्याकल्प्यः अयं जीवः, तस्य जीवस्य कल्पकः कः? अविद्याकल्प्यः अयं जीवः, तस्य जीवस्य कल्पकः का इति विवेचनीयम्। ज्ञातं वा? यतः अविद्यया जीवः कल्प्यते। कल्प्यते इत्युक्तौ कल्पना कस्य किञ्चित् निष्ठा भवति किल? किं निष्ठा? अविद्या इति वक्तुं न शक्यते अचेतनत्वात्, जीवः इति वक्तुं न शक्यते आत्माश्रय दोषप्रसङ्गात्। जीवकल्पकः जीव एव कथं भवितुमर्हति? अविद्या कल्प्यः जीवः। अविद्यया कल्प्यः इत्युक्तौ अविद्याकरणिका कल्पना, तस्याः कल्पनायाः विषयः जीवः इति भवति। अविद्याकल्प्यः जीवः केनचित् पुरुषेण कल्प्यः। कः पुरुषः जीवः इति वक्तुं न शक्यते, आत्माश्रयदोषः भवति। शुक्तिकारजतादिवत् अविद्याकल्प्यत्वात् जीवभावस्य इति। शुक्तिकारजतं यथा वा अविद्याकल्प्यं, तथैव जीवभावोऽपि अविद्याकल्प्यः। शुक्तिकारजतादिवत् जीवभावोऽपि अविद्याकल्प्यः। इदं वाक्यं कुतः उक्तम् इति चेत् अत्र अयं जीवभावः अविद्यया कल्प्यः, शुक्तिकारजतम् अविद्याकल्प्यम्। अविद्यया कल्प्यं शुक्तिकारजतम् अविद्याश्रयो वा
कल्पनाश्रयः भवति वा? अविद्याकल्प्यः रजतादिः, रजतादिरेव कल्पनाया आश्रयः भवति वा? न हि कल्प्यं कल्पनाश्रयः भवति। जीवभावः कल्प्यः, कल्प्यो हि जीवभावः, नाम कल्प्यो हि जीवः कल्पनायाः आश्रयः न भवति। इयम् अतिरिक्ता युक्तिः। पूर्वं तु आत्माश्रयदोषः उक्तः, भङ्ग्यन्तरेण स्वस्यैव कल्प्यस्य कल्पनाश्रयत्वं नास्ति इत्युच्यते। शुक्तिकारजतं कल्प्यं चेत् अचेतनत्वेनैव कल्प्यं तत्। तत्र जीवः तावत् चेतनत्वेन किल कल्प्यं, तथा चेत् तस्य कल्पनाशक्तिः अस्ति एव। कल्पनाशक्तिर्भवतु, यत् कल्पनायाः फलं भवति। कल्पनाविषयः इत्युक्तौ कल्पना अनन्तरकालीनः इति किल अर्थः। कल्पना अनन्तरकालीनः, कल्पनायाः आश्रयः कथं भवति? इतरेतराश्रयस्तु आत्माश्रयदोषः उक्तः। कल्पना अनन्तरकालीनः अयं जीवः कल्पनायाः आश्रयः कथं भवति? अयम् आश्रयः कल्पना अनन्तरकालीनः जीवः कल्पना कालं यावत् नास्ति किल, प्रथमक्षणे कल्पना आसीत् किल, तदानीम् इयं कल्पना किमाश्रित्य अभवत् इति प्रश्नः भवति किल। ब्रह्मैव कल्पकम् इति चेत् तर्हि ब्रह्मज्ञानमेव आयातम्। अविद्याश्रयः कल्पनाश्रयः ब्रह्मैव इति चेत् ब्रह्मज्ञानवादे पर्यवसानं भवति। किञ्च ब्रह्मज्ञानं यदि स्वीक्रियते, किं ब्रह्म जीवान् पश्यति वा न वा? ब्रह्मज्ञानं यदि स्वीक्रियते तर्हि इदं ब्रह्म जीवान् पश्यति वा न वा इति। पश्यति चेत् ईक्षापूर्विका विचित्रसृष्टिः नामरूपव्याकरणम् इत्यादि ब्रह्मणो न स्यात्। तत्र ब्रह्म जीवान् यदि पश्यति, यदि न पश्यति तर्हि ईक्षणपूर्वकजगत्सृष्टिः नामरूपव्याकरणम् इत्यादि कथं भवति? ब्रह्म जीवान् न पश्यति चेत् ईक्षणम्, ईक्षणशब्दस्य अभिध्यानम् इत्यर्थः, अभिमुखीकृत्य ध्यानम्। सम्मुखं किमपि नास्ति, न दृश्यते चेत् कथम् ईक्षापूर्विका सृष्टिः नामरूपव्याकरणं च भवेत्? अतः पश्यति अखण्डैकरसं ब्रह्म अविद्याम् अन्तरेण न जीवान् पश्यति इति ब्रह्मज्ञानप्रसङ्गः। ब्रह्म अखण्डैकरसं भवति, अखण्डैकरसं नाम निर्विशेषम् इत्यर्थः। निर्विशेषं ब्रह्म अखण्डैकरसम् इति प्रयोगः। अखण्डैकरसं नाम एकः रसः अखण्डः, अखण्डमेव एकः रसः यस्य तत् नाम स्वरूपापेक्षया अन्यत् किञ्चित् नास्ति इत्यर्थः। तर्हि निर्विशेषं ब्रह्म अविद्याम् अन्तरेण जीवान् द्रष्टुं न शक्नोति इति कृत्वा ब्रह्मज्ञानप्रसङ्गः। किम् अत्र उक्तमस्ति? जीवाज्ञानवादखण्डने ब्रह्म जीवान् पश्यति वा न वा इति ब्रह्मज्ञानवादखण्डनमेव भवति किल चेत् तत्र कल्पकं किम् इति पृष्टे ब्रह्म इति ब्रह्म कल्पकं चेत् इदं ब्रह्म जीवान् पश्यति वा न वा इति प्रश्नः। तर्हि ब्रह्मज्ञानवादे पर्यवस्यति। अत एव माया विद्या विभागवादोऽपि निरस्तः इत्यस्ति। अत एव इति तत्र ब्रह्म जीवान् पश्यति वा न वा इति विकल्प अपहत्वादेव ब्रह्म जीवान् पश्यति न वा इति विकल्प असहत्वादेव माया अविद्या विभागवादोऽपि निरस्तः इति।
अज्ञानमन्तरेण हि माययोपि ब्रह्मणा जीवदर्शित्वं न स्यात्। अज्ञानमन्तरेण अज्ञानं विना माययोपि ब्रह्मणः जीवदर्शनं न भवति। अत्र माया अविद्या इति अनयोः विभागः उक्तः। अत्रैव विकल्प्य दूषयिष्यति भगवान्। तत्र मायी भगवान् जीवं पश्यति इत्युक्तौ मायिनोऽपि मायाविशिष्टश्चेत् जीवं द्रष्टुं शक्नोति। तत्र आत्मा मायाविशिष्टश्चेत् जीवं द्रष्टुं शक्नोति। आत्मा निर्विशेषः, ब्रह्म निर्विशेषं। निर्विशेषमपि मायाविशिष्टं भवति चेत् जीवान् द्रष्टुं शक्नोति इति तेषां पक्षः। मायिनोऽपि ब्रह्मणः अज्ञानान्तरेण जीवदर्शित्वं नास्ति। तदेव वदति मायावी परान् अदृष्ट्वा मोहयितुं नालम्। माया अविद्या इत्यस्ति। माया नाम मोहकरी, परन्तु माया यस्य अस्ति तस्य अज्ञानं, तस्य किं भवति, भ्रमः नास्ति। यान् मोहयति तेषां भ्रमः भवति। तदेव वदति न च मायावी परान् अदृष्ट्वा मोहयितुम् अलम्। किमर्थमिदमुच्यते इति चेत् जीवदर्शित्वं वक्तव्यम्। जीवदर्शित्वं वक्तव्यम्। जीवम् अदृष्ट्वा कर्तुं न शक्नोति। जीवं पश्यतु। माया जीवदर्शनसाधनं भवतु इति चेत् नापि मायाविनो दर्शनसाधनम्। माया जीवानां दर्शने साधनं भवतु इति चेत् तत्र उच्यते दृष्टेषु परेषु तन्मोहनसाधनमाकृत्वा तस्य परे दृष्टाश्चेत् तेषां मोहनसाधनत्वमात्रं मायायामस्ति। परेषु दृष्टेषु तेषां मोहनसाधनत्वमात्रं मायायामस्ति। तावदेव। एवञ्च तत्र मायया दर्शनं न भवति। ते दृष्टाश्चेत् माया मोहनं करोति, तावदेव। परन्तु इति उच्यते ब्रह्मणः मायायाः इदं वैशिष्ट्यमस्ति। जीवदर्शनसाधनापि भवति, जीवमोहनस्यापि हेतुर्भवति इति। तर्हि अखण्डैकरसस्य परिशुद्धस्य स्वप्रकाशस्य ब्रह्मणः परदर्शन साधनं भवति माया चेत् तर्हि अविद्यैव भवति। अविद्यायाः इदमेव कार्यम्। अविद्यायाः इदमेव कार्यम् भेददर्शनं। परदर्शनं नाम भेददर्शनं। तर्हि माया भेददर्शन साधनं यदि भवति तर्हि मायायाः अपरं नाम अविद्या इति भविष्यति। इतः परं वदति अथमतं विपरीतदर्शनहेतुः अविद्या। अविद्या माययोः कश्चित् भेदः वर्तते। विपरीतदर्शनहेतुः अविद्या। माया तावत् मिथ्याभूतं पदार्थं मिथ्याभूतत्वेनैव दर्शयति। अतः ब्रह्मणः न विपरीतदर्शनहेतुः। भवता किम् उक्तं? तत्र माया यदि विपरीतदर्शनस्य हेतुः तर्हि किं भवति? अविद्यैव भवति। ब्रह्मणः भेददर्शनस्य यदि माया हेतुः तर्हि माया शब्दान्तरेण अविद्यैव भवति इत्युक्तम्। तत्र अथमतमित्यनेन उच्यते विपरीतदर्शनहेतुः अविद्या
माया तावत् मिथ्याभूतं वस्तु मिथ्यात्वेनैव दर्शयति इति उक्तम्। तत्र समाधानम् उच्यते चन्द्रैकत्वे ज्ञायमाने द्विचन्द्रदर्शनहेतोरपि अविद्यात्वात् इत्युक्तम्। कस्यचित् पुरुषेण चन्द्रैकत्वं ज्ञातम्। चन्द्रैकत्वे ज्ञातेपि द्वौ चन्द्रौ इति द्विचन्द्रदर्शनं भवति। तद्धेतुः अविद्या भवति। कोऽर्थः इति चेत् सत्यत्वेन दर्शनहेतुरेव दोषः, अपरमार्थप्रतिभासमात्र हेतुर्दोषः इत्युक्तम् श्रुतप्रकाशिकायाम्। चन्द्रैकत्वे ज्ञायमाने द्विचन्द्रदर्शनहेतोरपि अविद्यात्वात् इत्युक्तम्। न केवलम् अपुरुषार्थदर्शनहेतुत्वं, न केवलं सत्यत्वेन दर्शनहेतुरेव दोषः, किन्तु अपरमार्थप्रतिभासहेतुरपि दोषः इति श्रुतप्रकाशिकायामस्ति। कोऽर्थः चेत् असत्यं वस्तु सत्यत्वेन येन ज्ञायते सः दोषः। द्विचन्द्रस्थले किं भवति? अपरमार्थप्रतिभासः वर्तते। असत्यं वस्तु सत्यत्वेन न दृश्यते। असत्यस्य वस्तुनः सत्यत्वेन दर्शनहेतुरेव दोषः इति नास्ति, अपरमार्थ प्रतिभासहेतुरपि दोषः इत्युच्यते। अत्र पश्यतु, चन्द्रैकत्वे ज्ञायमाने द्विचन्द्रदर्शनहेतोरपि अविद्यात्वात् यदि च ब्रह्म मिथ्यात्वेनैव स्वव्यतिरिक्तं जानाति न तर्हि तन्मोहयति। न हि अनुन्मत्तः मिथ्यात्वेन ज्ञातान् मोहयितुम् ईहते। यदि च ब्रह्म मिथ्यात्वेनैव स्वव्यतिरिक्तं जानाति न तर्हि मोहयति। ततः प्राग् इयं पङ्क्तिरस्ति, चन्द्रैकत्वे ज्ञायमाने द्विचन्द्रदर्शनहेतोरपि अविद्यात्वादिति। अतस्तस्याः न अविद्यात्वम् इत्युक्तम्। तत्र मिथ्याभूतं पदार्थं मिथ्यात्वेनैव दर्शयति इति कृत्वा विपरीतदर्शनहेतुः न भवति, अतः अविद्यात्वं न इत्युक्तम्। तत्र उच्यते विपरीतदर्शनहेतुरेव अविद्या इति न, अपरमार्थप्रतिभासहेतुरपि अविद्यैव। अतः विपरीतदर्शनहेतुत्वमेव अविद्यायाः लक्षणम् इति न मन्तव्यम् इति अनेन वाक्येन उच्यते। तद्विषये किञ्चित् उपरि विचारः भविष्यति। ब्रह्म इतः परं दोषान्तरम् उच्यते। ब्रह्म मिथ्यात्वेनैव स्वव्यतिरिक्तं जानाति वा न वा? ब्रह्म स्वव्यतिरिक्तं मिथ्यात्वेन न जानाति चेत् तदानीं सा माया अविद्यैव भवति। सत्यत्वेन जानाति चेत् तद्दर्शनहेतुः अविद्या भवति। मिथ्यात्वेन यदि जानाति तर्हि मोहनं न भवति। न हि अनुन्मत्तः मिथ्यात्वेन ज्ञातान् मोहयितुम् ईहते। गीताभाष्ये भगवता इदं प्रतिपादितमस्ति, न त्वं नेमेन न चाधिपाः न चैरपविष्यम्। तत्र वा अन्यत्र कुत्रचित् मायाविषये किञ्चित् उक्त्वा अयम् उपदेशः एव परमते अयुक्तः भवति, कथं भगवान् उपदिशति एतत् सर्वं मिथ्या इति जानाति चेत् इत्यादिकं तत्र पृष्टं वर्तते।
इतः परम् एवं विभागः भवतु अपुरुषार्थ अपरमार्थ दर्शन हेतु अविद्या माया तु ब्रह्मणा न अपुरुषार्थ दर्शन हेतु तत्र अपरमार्थ दर्शन हेतुत्वं चन्द्रैकत्वे ज्ञायमाने द्विचन्द्र दर्शन हेतोरपि अविद्यात्वादित्युक्तम् तत्र किम् उक्तमिति चेत् मिथ्याभूतं वस्तु मिथ्यात्वेनैव माया दर्शयति इत्युक्तम् अतः विपरीतदर्शन हेतुर्नास्ति अतः मायायाः न अविद्यात्वम् इत्युक्तम् नैवम् इतरेण किम् उक्तम् विपरीतदर्शन हेतुरेव अविद्या इति नास्ति विपरीतदर्शन हेतुरेव अविद्या इति नास्ति अपरमार्थदर्शन हेतुरपि अविद्यैव अपरमार्थदर्शन हेतुरपि अविद्यैव द्विचन्द्रस्थले तथा वर्तते इत्युक्तम् तदुपरि अन्यः विषयः उक्तः ब्रह्ममिथ्यात्वेन स्वव्यतिरिक्तं यदि जानाति तर्हि न मोहयति इति इदानीं पूर्वपक्षी वदति अपुरुषार्थ अपरमार्थ दर्शन हेतुः अविद्या पश्यतु द्विचन्द्रस्थले अपुरुषार्थ अपरमार्थ दर्शन हेतुत्वं वर्तते दोषस्य अतः अविद्या माया तु ब्रह्मणः न अपुरुषार्थ दर्शन हेतु यद्यपि अपरमार्थ दर्शन हेतुः भवति अपरमार्थ दर्शन हेतुः भवति जीवादि विषयक दर्शन हेतुर्भवति तथापि अपुरुषार्थ दर्शन हेतुः नास्ति यदा ब्रह्मण अपुरुषार्थः नास्ति किल इति चेत् तत्र उच्यते द्विचन्द्रज्ञानं दुःखहेतुर्नास्ति अतः अपुरुषार्थः नास्ति तथापि अविद्यात्वं तत्र स्वीक्रियते द्विचन्द्रज्ञानहेतोः अपुरुषार्थ अपरमार्थ हेतुः अविद्या हेतुः दोषः अविद्या इति वक्तुं न शक्यते द्विचन्द्रज्ञानहेतौ अपरुषार्थहेतुत्वं नास्ति तथापि अपरुषार्थहेतुत्वाभावेपि तस्मिन् दोषे निरसनार्थं जनाः प्रयतन्ते अपरुषार्थ अपरमार्थ दर्शन हेतुरेव अविद्या इत्युक्तौ द्विचन्द्रज्ञानस्थले यो दोषः भवति तस्य अविद्यात्वं न भवेत् अविद्यात्वं न भवति चेत् मास्तु इति इष्टावृत्तिः कर्तुं न शक्यते जनाः तन्निरसने प्रवर्तन्ते किल अपरुषार्थहेतुत्वाभावेऽपि किञ्च माया अपरुषार्थदर्शनकरी न भवति इति उच्यते तर्हि ब्रह्मस्वरूप अनुबन्धिनी सा अनुच्छेद्या स्यात् ब्रह्मणः अपरुषार्थदर्शनहेतुः न भवति माया इत्युक्तौ तर्हि तस्याः किमर्थम् उच्छेदः कर्तव्यः तर्हि ब्रह्मस्वरूप अनुबन्धिनी माया स्यात् नाम ब्रह्म यथा भवति तथैव मायापि भवेत् ब्रह्मस्वरूप अनुबन्धिनी नित्य ब्रह्मस्वरूप तर्हि अनुच्छेद्यतया नित्या ब्रह्मस्वरूप अनुबन्धिनी स्यात् एतेव मायायाः निरसनमेव न कर्तव्यम् ब्रह्म यथा नित्यं भवति तथा मायापि अनिरसनीया भवेत् तेषामपि निरसनीयमिति ब्रह्म व्यतिरिक्तं सर्वं निरसनीयं किल मायापि यथा अविद्या निरसनीया तथैव मायापि निरसनीया प्रष्टव्यं किमस्ति ब्रह्म व्यतिरिक्तं सर्वं मिथ्या किल निरसनीयं किल निर्विशेषं ब्रह्मैव सत्यम् अस्तु को दोषः मायापि ब्रह्मस्वरूप अनुबन्धिनी नित्या भवतु चेत् द्वैतदर्शनमेव दोषः द्वैतदर्शनं दोषः इति भवता उक्तं द्वैतदर्शनमेव दोषः यत्र हि द्वैतमिव भवति यदा तु द्वैतम् इव अनुभवति यत्र तस्य सर्वम् आत्मैव अभूत् तत् केन कं पश्येत् तत्र आत्मैवाभूत् विजानतः इति ईशावास्ये वर्तते अत्र तु अन्यत्र यत्र तु अस्ति सर्वम् आत्मैव अभूत् तत् केन कं पश्येत् बृहदारण्यकवाक्यम् आत्मैव अभूत् आत्मैव भाति
सर्वम् आत्मतादात्म्यापन्नमेव भाति तत् केन कं पश्येत् इति उक्तम्। तत्र अद्वैतश्रुतयः प्रकुप्येयुः। जीवदर्शनम् अपुरुषार्थप्रतिभासः न भवति इति कथम् उक्तम्? अपुरुषार्थमेव किल तदपि? तदेव उच्यते जीवदर्शनं जीवाः मिथ्याभूताः, मिथ्याभूतानां जीवानां मिथ्यात्वेनैव दर्शनं यदि भवति तत् अपुरुषार्थकरं अपुरुषार्थकरं न भवति किल। मिथ्याभूतस्य पदार्थस्य मिथ्यात्वेनैव ज्ञानं, तस्य दर्शनस्य हेतुः माया इत्युक्तम्। तर्हि यदि अपुरुषार्थकरी न भवति माया तर्हि तस्याः निराशः किमर्थं कर्तव्यः इति पृच्छति। तत्र सः वदति अद्वैतश्रुतयः परमार्थविषयाः, माया तु अपरमार्थः। अद्वैतश्रुतयः परमार्थविषयाः, माया तु अपरमार्थभूता, अतः विरोधः नास्ति इति चेत् अपरिच्छिन्न आनन्दैकस्वरूपस्य ब्रह्मणः अपरमार्थभूत मायादर्शनं तद्वत्ता च अविद्यामन्तरेण नोपपद्यते। अपरिच्छिन्न आनन्दैकस्वरूपस्य ब्रह्मणः अपरमार्थभूत मायादर्शनं तद्वत्त्वञ्च अविद्यामन्तरेण न सम्भवति। अखण्डैकरसस्य ब्रह्मणः अपरमार्थभूत माया विषयकं यद्दर्शनं मायावत्त्वञ्च अविद्यामन्तरेण न सम्भवति। किञ्च नित्या अपरमार्थभूता इयं माया किमर्था? अनया माया किं प्रयोजनं ब्रह्मणः? जीवमोहनं प्रयोजनम् इति चेत् तत्र पृच्छते अपुरुषार्थेन मोहनेन किं प्रयोजनं? क्रीडा इति चेत् अपरिच्छिन्नानन्दस्य किं क्रीडया प्रयोजनं? न परिपूर्णभोगानामेव राजादीनां लोके क्रीडा पुरुषार्थत्वेन दृष्टा किल इति चेत् नैवं इह उपपद्यते, न एवं इह उपपद्यते। बहु परिहासं करोति। अपरमार्थभूताः सर्वे भवतां पक्षे, ब्रह्म व्यतिरिक्ताः सर्वेपि अपरमार्थभूताः, अपरमार्थभूतैः क्रीडोपकरणैः अपरमार्थतया प्रतिभासमानैः निष्पन्नया अपरमार्थभूतया क्रीडया अपरमार्थभूतेन तत्प्रतिभासेन अनुत्मुक्तानां क्रीडारसः न निष्पद्यते। तत्र क्रीडोपकरणानि अपरमार्थानि असत्यानि, तत्र अपरमार्थत्वेन प्रतिभासः वर्तते तेषां विषये, ते अपरमार्थः, तेषाम् अपरमार्थत्वेनैव ज्ञानं वर्तते। क्रीडापि अपरमार्थभूता। तत्र क्रीडया यः प्रतिभासः, क्रीडाविषयकः प्रतिभासः भवति, सोऽपि अपरमार्थभूतः। तेन प्रतिभासेन कथम् अनुन्मत्तानां क्रीडारसः भविष्यति इति। किञ्च ब्रह्म मायाश्रयतया अभिमतम्, मायाश्रयतया अभिमतं ब्रह्मापेक्षया अविद्याश्रयतया अभिमतो जीवः भिन्नः कल्प्यते इत्यपि अयुक्तम्। इयं कल्पना कस्य भवति? ब्रह्मणः, जीवस्य वा तदन्यस्य वा इत्यादि विकल्पासहत्वात् जीवस्य कल्पना सम्भवश्च पूर्ववदेव द्रष्टव्यः। अन्योन्याश्रयादि दोषः अपि भवति, अन्योन्याश्रयः भवति, कल्पकाभावः भवति। स्वयमेव कल्पकश्चेत् आत्माश्रयः भवति। अतः ब्रह्मैव अनादि अविद्याशबलं स्वगत नानात्वं पश्यति इति अद्वितीयत्वं ब्रह्मणः अभ्युपयद्भिः
अभिपेत्यम् अतः ब्रह्मैव अविद्याशबलम् ब्रह्म अविद्याशबलम् नाम अविद्या विशिष्टम् तत् स्वगतनानात्वं पश्यति इति पूर्वपक्षिणा जीवाज्ञानवादिना उक्तं बन्धमोक्षव्यवस्था सिद्ध्यर्थं जीवाज्ञानवादः कल्प्यते इत्युक्तम् तत्र उच्यते बन्धमोक्षव्यवस्था सिद्ध्यर्थं जीवाज्ञानं कल्प्यते इति ब्रह्माज्ञानवादिनः विषये न वक्तव्यं न प्रष्टव्यम् अन्येषां सविधे उच्यताम् ब्रह्माज्ञानवादिनः न तच्छोद्यम् एकमेव ब्रह्म स्वीक्रियते तद्ब्रह्म अज्ञं भवति स्व अज्ञाननिवृत्त्या मोक्ष्यमाणं भवति तद्ब्रह्म एवञ्च बद्धमुक्तादिव्यवस्थैव अस्माकं मते नास्ति बद्धमुक्तादिव्यवस्था सिद्ध्यर्थं तत्र जीवाः अनन्ताः कल्प्यन्ते जीवाज्ञानवादः स्वीक्रियते इति भवता वक्तुं न शक्यते कुतः बद्धमुक्तव्यवस्थैव अस्माकं मते नास्ति एकमेव ब्रह्म अज्ञं परं ब्रह्मैवाज्ञं ब्रह्मपरिगतं संसरति तत् परोपाध्यादीढम् इति प्रयुक्तः भास्करपक्षः एकस्यैव ब्रह्मणा अज्ञस्य स्व अज्ञाननिवृत्त्या मोक्ष्यमाणत्वं स्वीक्रियते इदेव मया पूर्वे उक्तं किल शुको मुक्तः वामदेवो मुक्तः इत्यादिकं तु न स्वीक्रियते ब्रह्माज्ञानवादे तर्हि बद्धः मुक्तः शिष्यः आचार्यः इत्यादि व्यवस्था कथं सम्भवति इत्यादि व्यवस्थाः काल्पनिकाः यथा स्वप्नदर्शिनः एकस्य बहुकल्पनाः भवन्ति तद्वत् एकस्य अविद्यया सर्वकल्पना भवति इति स्वीक्रियते स्वप्नदृक्पुरुषः वर्तते तेन शिष्य आचार्यादयः सर्वेपि दृश्यन्ते सर्वेपि तदविद्याकल्पिता एव भवन्ति एवञ्च जीवभेदेन अविद्याभेदकल्पनमपि अयुक्तं बह्वविद्याकल्पनमपि न युक्तिवत् पारमार्थिकी बद्धमुक्तादिव्यवस्था अपि पारमार्थिकी स्वपरव्यवस्था अहं भवदपेक्षया अन्यः सः मदपेक्षया अन्यः इत्यादि व्यवस्थापि जीवाज्ञानवादिना अपि नाभिपेयते जीवाज्ञानवादेपि पारमार्थिकबन्धमोक्षव्यवस्था न स्वीक्रियते अपारमार्थिकी बन्धमोक्षव्यवस्था तावत् एकस्यैव अविद्यया उत्पद्यते एकया अविद्यया सम्भवति इति तत्र बन्धमोक्षव्यवस्था कथम् इति प्रश्नः कृतः ब्रह्माज्ञानवादी विषये अयं प्रश्नः न कर्तव्यः ब्रह्म एकं तस्य अज्ञानं वर्तते अज्ञानेन संसरति ब्रह्म तस्य अज्ञानस्य निवृत्त्या मोक्षो भवति एवञ्च ब्रह्म एकं तस्य अज्ञानस्य निवृत्त्या मोक्षो भवति इति चेत् बद्धमुक्तादि व्यवस्था एव नास्ति तर्हि अयं बद्धः अयं मुक्तः अयं शिष्यः अयं आचार्यः इति व्यवस्था वर्तते सर्वापि काल्पनिकी यथा स्वप्नदर्शी एकः वर्तते तस्य बहुप्रकारेण कल्पनाः भवन्ति किल तद्वत् एकस्य अविद्यया सर्वा कल्पना वर्तते इत्युच्यते तत्र पश्यन्तु स्वप्नदृक् एकः
तेन शिष्याचार्याः दया बहवः दृश्यन्ते एकस्मिन्नेव काले ते सर्वेपि तदविद्याकल्पिता एव तस्य अज्ञानेन तत्र बहवः पदार्थाः बहवः पुरुषाः प्रतिसम्बन्धिनः बहवः कल्पिताः सन्ति। शिष्यः आचार्यः सर्वोऽपि स्वप्नदर्शी पश्यति। तद्वत् बहु अविद्याकल्पनमपि नापेक्षितम्। एकस्य अविद्यया सर्वं भवितुमर्हति। पारमार्थिकी बन्धमोक्षव्यवस्था स्वपरव्यवस्था जीवाज्ञानवादी अपि नास्ति किल। जीवाज्ञानवादी बन्धमोक्षव्यवस्थां पारमार्थिकीम् अभ्युपगच्छति वा? सोऽपि नाभ्युपगच्छति। यदि अपारमार्थिकी बन्धमोक्षव्यवस्था वक्तव्या तर्हि एकस्य अविद्यया उच्यताम्। एकया अविद्यया सर्वम् उच्यताम् इति स्थितिः। प्रयोगः बन्धमोक्षव्यवस्थाः स्वपरव्यवस्थाश्च स्वाविद्याकल्पिता अपरमार्थिकत्वात् स्वप्नदृष्टव्यवस्थावत् एकमनुमानम्। शरीरान्तराण्यपि मयैव आत्मवन्ति शरीरत्वात् एतच्छरीरवत्। एतादृश अनुमानं सर्वेषां भवति। अतएव सर्वेपि मोक्षोपाये प्रवर्तते। शरीरान्तराण्यपि मयैव आत्मवन्ति इति मम अनुमानं भवतामपि तदेव अनुमानम्। मयैव आत्मवन्ति शरीरत्वात् एतच्छरीरवत्। शरीरान्तराण्यपि मदविद्याकल्पितानि शरीरत्वात् कार्यत्वात् जडत्वात् कल्पितत्वात् वा। शरीरान्तराण्यपि मदविद्याकल्पितानि कुतः? शरीरत्वात् कार्यत्वात् जडत्वात् कल्पितत्वात् मच्छरीरवत् एतच्छरीरवत्। विवादाध्यासितं चेतनम् अहमेव चेतनत्वात्। विवादाध्यासितं चेतनजातं सर्वेपि चेतनाः अहमेव। कुतः? चेतनत्वात्। यद् अचेतनं यद् अनहं तद् अचेतनं दृष्टम् यथा घटः। अतः स्वपरविभागः बद्ध मुक्त शिष्याचार्यादि व्यवस्थाश्च एकस्य अविद्यया कल्पिताः। द्वैतवादिनापि बद्धमोक्षव्यवस्थाद्रूपवादा एतावत्पर्यन्तं जीवाज्ञानवादं खण्डयित्वा सः ब्रह्माज्ञानवादी द्वैतवादं खण्डयति। बद्धमुक्तव्यवस्था भवतां मते कथं वक्तुं शक्यते? द्वैतवादे तत्र अतीताः कल्पाः अनन्ताः। एकैकस्मिन्नपि कल्पे एकैकमुक्तावपि सर्वेषां मोक्षसम्भवात् अमुक्त अनुपत्ते। अतीताः कल्पाः अनन्ताः। एकैकस्मिन् कल्पे एकस्य मुक्तिः जाता चेत् इदानीम् अमुक्तः एव कोऽपि न भविष्यति। अमुक्तः एव कश्चित् न भवति। प्रत्येकं कल्पे एकः अवश्यं मुक्तः इति कोणीयम्। बहवः मुक्ताः भवन्ति। एकः मुक्तः भवति चेदपि कल्पः नाम अनन्तत्वात् सर्वे मुक्ताः भवन्ति किल इति चेत् तत्र उच्यते अनन्तत्वात् आत्मनाम् अमुक्ताश्च सन्ति। आत्मानः कल्पसङ्ख्यापेक्षया अतिरिक्तसङ्ख्याकाः। अतः अवशिष्टाः बहवः अमुक्ताः भवन्ति इति चेत् किमिदम् अनन्तत्वम् असङ्ख्येयत्वम्। किं नाम अनन्तत्वम्? मया बाल्ये पठितम् अनन्तत्वसङ्ख्याव्याप्य धर्मपर्याप्तहितत्वम् इति। तथा न वक्तव्यम्। सङ्ख्यात्व व्याप्य धर्म वत्पर्याप्तरहितत्वम् इति वक्तव्यम्। संख्यात्वव्याप्य धर्म तत्तत् संख्यागताः धर्माः तद्वत्पर्याप्तिरहितत्वम्। तद्वती या काचित् संख्या भवतु तस्याः पर्याप्तिः अत्र नास्ति इत्युच्यते।
तत्र भूयस्त्वात् अल्पज्ञैः अस्माभिः गणयितुं न शक्यते चेदपि ईश्वरः सर्वज्ञ तस्य संख्येया एव अतः असंख्येयत्वम् अनन्तत्वमिति वक्तुं न शक्यते तेनापि इदम् असंख्येयम् इत्युक्तौ तस्य सर्वज्ञत्वेन मास्तु तत्र आळन्द श्रीसूक्तिः वर्तते तदा तां श्रीसूक्तिमनुसृत्य वदति आत्मनां निस्संख्यत्वात् आत्मनां संख्या नास्ति अतः संख्यायाः अवधिः अविद्यमानः इति कृत्वा तदज्ञानं दोषाय न भवति यन्नास्त्येव तदज्ञताम् अनुगुणां सर्वज्ञताया विदुः अतः ईश्वरस्य अविद्यमान संख्या वेदन अभावः न असर्वज्ञम् आपादयति इति चेत् तत्र उच्यते संख्या नास्ति इति वक्तुं न शक्यते संख्या हि भेदव्याप्या वर्तते भेदाः सन्ति चेत् संख्या नास्ति इति कथं वक्तुं शक्यते आत्मानः भिन्नः तत्र भेदः अस्ति चेत् संख्या नास्ति इति कथं वक्तुं शक्यते इति उच्यते अनुमानेन प्रदर्शयति आत्मानः संख्यावन्तः भिन्नत्वात् मार्ष सल्षप घटपटादिवत् अपि च आत्मनां भिन्नत्वं परस्परं भेदः यदि स्वीक्रियते तर्हि घटादिवत् जडत्वम् अनात्मत्वं च प्रसजति आत्मानः जडाः अनात्मानः क्षयिणः कुतः भिन्नत्वात् इति ब्रह्मणश्च अनन्तत्वं न स्यात् ब्रह्मणश्च अनन्तत्वम् अपि नास्ति ब्रह्मणश्च अनन्तत्वं न स्यात् अनन्तत्वं नाम किं ब्रह्मणः देशकालवस्तुपरिच्छेदरहितत्वं किल यदि तत्र आत्मानः भिन्नाः भवन्ति तर्हि ब्रह्मभिन्नं द्वितीयं वस्तु यदि भवति तर्हि वस्तुपरिच्छेदरहितत्वं कथं वक्तुं शक्यते तदेव अनन्तत्वं न परिच्छेदरहितत्वं भेदवादे च वस्तुन्तराद् विलक्षणत्वेन ब्रह्मणः ब्रह्म वस्तुन्तराद् यदि विलक्षणं भवति तर्हि वस्तुनः परिच्छेदरहितत्वं न शक्यते वक्तुम् वस्तुन्तरभावे एव हि वस्तुतः परिच्छेदः वस्तुन्तरम् अस्ति चेत् वस्तुतः परिच्छेदः अस्ति इत्यर्थः वस्तुनः परिच्छिन्नस्य देशतः कालतश्च अपरिच्छिन्नत्वेन च न युज्यते अपि च वस्तुन्तरात् परिच्छेदाभावः वस्तुपरिच्छेदाभावः तत्र वस्त्वन्तरभावः वस्तुपरिच्छेदः सर्वत्रापि तः इत्यस्ति नः इति भवितव्यम् अस्मिन् पुस्तके यदि वस्तुतः परिच्छिन्ना भवन्ति आत्मानः अथवा ब्रह्म यदि वस्तुतः परिच्छिन्नं तर्हि देशकालपरिच्छेदो भवितुमर्हति यतः अन्यद्वस्तु अस्ति चेत् वस्तुपरिच्छेदः भवति अन्यद्वस्तु यदि स्वीक्रियते तर्हि तस्य वस्तुना अधिकरणं नास्ति किल अतः देशपरिच्छेदः आगच्छति कालपरिच्छेदो भविष्यति कालतः परिच्छेदो भविष्यति तथा सर्वे चेतनाः ब्रह्म च वस्तुनः परिच्छिन्नाः देशकालाभ्यामेव परिच्छिद्यन्ते एवञ्च सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिभिः सर्वप्रकारपरिच्छेदरहितत्वं वदद्भिः विरोधः उत्पत्तिविनाशादयश्च जीवानां ब्रह्मणश्च प्रसज्येरन् ब्रह्मणः जीवानां उत्पत्तिविनाशादयश्च भविष्यन्ति
वस्तुपरिच्छेदराहित्यम् अनन्तत्वे घटकम्। वस्तुपरिच्छेदराहित्यम् यदि न स्वीक्रियते, वस्तुपरिच्छेदः यदि स्वीक्रियते, तर्हि वस्तुपरिच्छेदः देशपरिच्छेदकालपरिच्छेदं व्याप्यः। वस्तुतः परिच्छिन्नं यद् वस्तु वर्तते तत् देशतः परिच्छिन्नं भवति, किञ्च कालतः परिच्छिन्नं भवति। तत् कथम्? वस्तुतः परिच्छिन्नं वस्तु कालतः परिच्छिन्नं कथं भवितुमर्हति? परमाणुः वस्तुतः परिच्छिन्नं भवति, परन्तु नित्यं किल? कालपरिच्छेदाभावो नाम नित्यत्वं भवितुमर्हति किल इति चेत्, नित्यत्वं भवितुमर्हति किल इति चेत् अयमाशयः वस्तुन्तरात् विलक्षणत्वेन वस्तुतः परिच्छिन्ना एव घटादयः देशतः कालतश्च परिच्छिन्नाः दृष्टा घटादिदृष्टान्तेन देशकालपरिच्छेदः साध्यते। तथैव सर्वे चेतनाः ब्रह्म च वस्तुतः परिच्छिन्नाः देशकालाभ्यां परिच्छिद्यन्ते, तथैव दृश्यन्ते अस्माभिः। वस्तुतः परिच्छिन्नाः चेतनाः ब्रह्म च देशतः कालतश्च परिच्छिन्नाः दृश्यन्ते। एवञ्च सत्यं ज्ञानवन्तं ब्रह्म इत्यादिभिः सर्वप्रकार परिच्छेदरहितत्वं वदद्भिः विरोधः। सर्वप्रकार परिच्छेदरहितत्वं वदद्भिः विरोधः भवति। उत्पत्तिविनाशादयश्च जीवानां ब्रह्मणश्च प्रसज्येन। कालपरिच्छेद एव हि उत्पत्तिविनाशभागित्वम् इति उच्यते। कालपरिच्छेदः उत्पत्तिविनाशभागित्वम्। उत्पत्तिविनाशादयश्च जीवानां ब्रह्मणश्च प्रसज्येन। कुतः? सर्वप्रकार परिच्छेदरहितत्वं वदता श्रुतिवाक्येन विरोधः भवति। अतः एकस्यैव अपरिच्छिन्नस्य ब्रह्मणः एकमेव अपरिच्छिन्नं ब्रह्म तस्य अविद्यानिवृत्तये ब्रह्मादिस्तम्भपर्यन्तं गतं जगत्। अतः एकस्यैव अपरिच्छिन्नस्य ब्रह्मणः अविद्या विजृम्भितं ब्रह्मादिस्तम्भपर्यन्तं गतं जगत्। सुखदुःखप्रतिसन्धानव्यवस्थादयोऽपि स्वाप्नव्यवस्थावत् अविद्या स्वाभाव्यादुपपद्यन्ते। सुखदुःखप्रतिसन्धानव्यवस्था कथम्? स्वाप्नव्यवस्था कथं क्रियते? तद्वत् अपारमार्थिकव्यवस्था। तस्मात् एकमेव नित्य मुक्त स्वप्रकाश स्वभावम् अनादि अविद्यावशात् जगदाकारेण विवर्तते इति परमार्थतः ब्रह्म व्यतिरिक्ताभावात् तस्य तदनन्यत्वं जगतः। तस्मात् एकमेव ब्रह्म नित्य मुक्त स्वप्रकाश स्वभावं वर्तते, अनादि अविद्यावशात् जगदाकारेण विवर्तते। अनादि अविद्यावशात् जगत्प्रकारक प्रतिभास विषयः भवति। जगदाकारेण विवर्तते इत्यस्य अर्थः जगत्प्रकारक प्रतिभास विषयः इति परमार्थतः ब्रह्म व्यतिरिक्तं किमपि नास्ति इति कृत्वा कारणात् कार्यस्य अनन्यत्वं सिद्धम्। निर्विशेष सुप्रकाशमात्रं ब्रह्म अनादि विद्यातिरोहितस्वरूपं सुगतनानात्वं पश्यति इत्येतत्। अत्र प्रधानपूर्वक्षि खण्डयति ब्रह्मज्ञानवान्। निर्विशेष चिन्मात्र सुप्रकाशं ब्रह्म अनादि विद्यातिरोहितस्वरूपं सुगतनानात्वं पश्यति। निर्विशेष सुप्रकाशं ब्रह्म अनादि अविद्यातिरोहितस्वरूपं सत् स्वगत नानात्वं पश्यति इति भवता युक्तं तदा युक्तं। प्रकाशस्वरूपस्य निरंशस्य प्रकाशनिवृत्तिरूप तिरोधाने स्वरूपनाशः एव भविष्यति। उत्पत्तिप्रतिबन्धो वा विद्यमानस्य विनाशो वा
प्रकाशस्य अनुत्पाद्यत्वादेव उत्पत्ति प्रतिबंध रूप तिरोधानं वक्तुं न शक्यते। विद्यमानस्य विनाशः इत्युक्तौ प्रकाशस्वरूपस्य ब्रह्मणय विनाशः उक्तः स्यादिति तिरोधान अनुपत्ति प्रकरणे उक्तम्। तिरोधान असंभवादिभ्यः सकल प्रमाण विरुद्धं स्ववचन विरुद्धं चेति पूर्वमेव उक्तम्। तत्र नित्यत्वादि साधक स्ववचन विरुद्धं वर्तते। यत् पुनरुक्तम् कारण व्यतिरिक्तं कार्य युक्तिबाधितत्वेन शुक्तिकारकदादिवत् भ्रमः इति भ्रमाणां भ्रमविषयः। कारण व्यतिरिक्तं कार्यं सर्वं भ्रांति सिद्धम् असत्यम् इत्युक्तं तदा अयुक्तं। युक्तिः कापि नास्ति। तत्रोच्यते अनुवर्तमानत्वात् कारणमात्रस्य सत्यत्वं व्यावर्तमानत्वात् घटशरावात् कार्याणाम् असत्यत्वमिति। तदपि अन्यत्र दृष्टस्य अन्यत्र व्यावर्तमानता न बाधिका इत्यादिभिः पूर्वमेव परिहृतम्। तत्र अन्यत्र दृष्टस्य अन्यत्र व्यावर्तमानता कथं बाधिका? यस्मिन् देशे यस्मिन् काले योऽर्थः प्रतिपन्नः तस्मिन् देशे तस्मिन् काले तस्य अभावः यदि प्रतिपन्नः भवति तदानीं दोषः, तदानीमेव दोषः। सामान्यतः यत्र कुत्रापि व्यावर्तमानत्वं कस्मिंश्चित् देशे कश्चित् पदार्थः काले वा दृष्टः, तस्य पदार्थस्य अन्यस्मिन् काले अन्यस्मिन् देशे अभावः प्रतिपन्नश्चेत् मिथ्यात्व साधनं कथं कर्तुं शक्यते? अन्यत्र दृष्टस्य अन्यत्र व्यावर्तमानस्य अन्यत्र दृष्टस्य अन्यत्र व्यावर्तमानता न बाधिका इत्यादिभिः पूर्वमेव परिहृतम्। अनन्तरम् उक्तम् सदसद अनिर्वचनीयत्वेन कार्यस्य मृषात्वम्। सच्चेत नोपलभ्येत असच्चेत न प्रतीयेत, सच्चेत न बाध्येत असच्चेत न प्रतीयेत। तत्र उपलभ्यमानत्वात् असद्भिन्नत्वं विनाशित्वात् सद्भिन्नत्वं च स्वीक्रियते इति कृत्वा सदसद अनिर्वचनीयत्वं कार्यस्य इति मृषात्वम् इत्युक्तम्। तदपि अयुक्तम्। उपलब्धिविनाशयोगो हि न मिथ्यात्वं साधयति किन्तु अनित्यत्वम्। उपलब्धिविनाशयोगः मिथ्यात्वसाधकः न भवति, अनित्यत्वसाधकः भवति। उपलब्धिविनाशयोगो हि अनित्यत्वसाधकः। कदाचित् उपलभ्यते कदाचित् विनश्यति इत्युक्तौ सा पदार्थः अनित्यत्वसाधकः भवति, अनित्यत्वसाधकः भवति, मिथ्यात्वसाधकः न भवति। तदेव वदति यद्देशकालसम्बन्धितया यदुपलब्धं तद्देशकालसम्बन्धितया बाधितत्वमेव तस्य मिथ्यात्वे हेतुः। देशान्तरकालान्तरसम्बन्धितया उपलब्धस्य अन्यदेशकालसम्बन्धित्वेन बाधितत्वं अन्यदेशकालसम्बन्धित्वेन बाधितत्वं देशान्तरकालान्तर अव्याप्तिमात्रं साधयति। देशान्तरे कालान्तरे च नास्ति इति प्रतिपादयितुं समर्थं तावदेव, न तु मिथ्यात्वं किल। देशान्तरकालान्तरसम्बन्धितया उपलब्धस्य अन्यदेशकालसम्बन्धित्वेन बाधित्वम् अन्यदेशे अन्यस्मिन् काले नास्ति इति ज्ञानविषयत्वं वर्तते किल। तत् तस्मिन् देशे तस्मिन् काले अभावं बोधयेत्, तावता मिथ्यात्वं न प्रतिपादयेत्। प्रतिप्रयोगश्च घटादिकार्यं सत्यं देशकालादिप्रतिपन्नो बाधो अबाधितत्वात् आत्मवत् घटादिकार्यं सत्यं देशादिप्रतिपन्नो बाधौ देशकालादिप्रतिपन्नो बाधौ देशकालादिरूपः यः प्रतिपन्नो बाधि स्वप्रकारक प्रतिपत्तिविशेषीभूतः इत्यर्थः। स्वप्रकारक प्रतिपत्तिविशेषीभूतः प्रतिपन्नशब्दस्य अर्थः। तत्र अबाधितत्वात् प्रतिपन्नोपादौ अबाधितत्वात् घटादिकार्यस्य सत्यत्वेव असत्यत्वाभावः नास्ति।